विमूरुपाद उच्यते ब्राह्मणो जमुखमाजिद्बाहुराजन्यः वृतः ऊरु ददशे प्रीजपभ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः दक्योः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासिदन्तरिक्षं विष्णुः निभूतमवर्तत पद्भ्यासुर्निर्दिशा सूत्रा तथा लोकावसर्वन्न यत्पुरुषेण हविषा देवयज्ञमतन्मत वसन्तो ज्याजीनाजिविघ्नः शरथभिः सप्ताश संवरिधयतिः सप्तसमिधः कृताः देवाय जगन्तन्वानः पतन् पुरुषं वशुं यज्ञेन यज्ञमयजन्त देवतानि धर्माणि प्रथमायाजन्त देहनाकं महिमानः सजन्त यत्र पूर्वेदाध्याः सन्ति देवाः अभ्यः संवृतः पृथिवीरजाज विश्वकर्मणः समवर्तताग्रे चतुष्टापि तथद्रूपमेति तन्मद्दश देवत्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तमदित्यवर्णः तमसः परस्तात् त्वमेव विदित्वा मृत्युमेति नान्यः बन्धा विद्यते यनाय प्रजापति चरति गर्भे अन्तरजायतानो बहुधा विजायते तस्य योनिं परिपश्यन्ति धीरा तस्मिन् ततुर्भुवनानि विश्वा यो देवेभ्यो तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातु नमो रुचाय ब्रह्मणे रुचं ब्राह्मणनयन्तु देवग्रे तदब्रुवन्नगुरुं ब्राह्मणो विद्यादस्य देव असन्मते रेचते लक्ष्मी जवन्यहोरात्रिपाशि नक्षत्राणि रूपमसिनो व्यासम्म एतन्निजानमुं ज्ञानधर्मलोकमय ज्ञानः हरिः ओं जोदितामुखभवनभीमो घनघनः भुवनदर्शनेन सङ्क्रन्दनेन विहये कबीरः शतकुण्डेन जजाकविन्द्रः सङ्क्रन्दनेन निमिषेण दित्तुनाकारेण दुर्जवनेन दित्तुना तदिन्द्रेण एतदशब्दं दूरः यदुहस्तेन रुणाशो हरिषुहस्ते शनिसंज्ञभिर्वशे सकुंसृष्टा सयुधो इन्द्रो गणेन सकुंसृष्टा चित्रप्रभाहोराद्धप्रथमावतेतविगाता बृहस्पते परिदीयते हरक्यो हवित्रापवादमानः प्रबन्धन्तेन ब्रह्मयुधादेन्द्रास्ताकं मेधवितारथाराम बलविज्ञाय तवीरः प्रवीरः सहस्वानवादि सहमानग्रह अभिवीराभिषत्वा सहजाजैन्द्ररथमादितगोवित गोत्रभितं गोवितं वज्रमाहुजयन्तमजक्रमणकमोजसायकं सदातनुविरायद्भन्द्रं सखेऽनुशक्कुम्रवध्यम् अभिगोत्राणि सहसागामानुः दुश्चवनः भूतनाघाटितिस्माकं सेनावतावयस्तु इन्द्रः सन्नेता बृहस्पतिर्दक्षिणायज्ञपुरयेतु सोमः देवसेनानामभिभ